मधुनतमुतो गतो मधुमत्पाति मधुं रजः मधुदेवरस्तुनः पिता मधुमानो वनस्पति मधुमान् अस्तु सूर्यः माध्वीर्गावो भवन्तु नः मधु स्नानं समर्पयामि संसदा शिवाय नमः पुनः जलस्नानम् ओं वरुणस्योतं वनमसि वरुणस्य कम्बचर्जनिष्ठो वरुणस्य सदन्यसि वरुणस्य सदन्यसि प्रसाद ले लिया ओम संसदा शिवाय नमः शर्करा स्नानं समर्पयामि संसदा शिवाय नमः जल स्नानम् ओम वरुणस्योतं वनमसि वरुणस्य जलस्य ओम वरुणस्योतं वनमसि वरुणस्य कम्बचर्जनिष्ठो एक घंटा में काम हो गया है कि हम लोग ओम वरुणस्योतं वनमसि वरुणस्य कम्बचर्जनिष्ठो वरुणस्य सदन्यसि वरुणस्य सदन्यसि वरुणस्य सदन्यसि ओम वरुणस्योतं वनमसि वरुणस्य कम्बचर्जनिष्ठो वरुणस्य सदन्यसि वरुणस्य सदन्यसि सदन्यसि